సాక్షాత్ వేదనారాయణే వచ్చినట్టు గుర్తు పెట్టుకొని శ్రద్ధగా వినండి. యోంత ప్రవిశ్య వాచమిమాం ప్రసుప్తాం సంజీవయతి అఖిల శక్తిధర స్వధామ్నా అన్యాంశ్చ హస్తచరణ శ్రవణ త్వగాదీన్ ప్రాణాన్ నమో భగవతే పురుషాయ తుభ్యం. యా సత్సంస్కృతి సంప్రదాయ జననీ యా సర్వ విద్యా ప్రసూ యా దేశస్య జనస్య సర్వవచసాంచ ఐక్య ప్రదానోద్యతా యా వేదోపనిషత్ పురాణచయ సత్కావ్యశ్రియా రాజతే సా భాషాద్యుసదాం సదా విజయతాం ఆచంద్రతారారుణం. రత్నాకరాధౌతపదాం హిమాలయ కిరీటినీం బ్రహ్మరాజర్షి రత్నాఢ్యాం వందే భారతమాతరం వందే భారతమాతరం. స్వధామ్నా కాండేన ప్రతిహత తమస్కాండమనిశం సుధాసద్ర్యకుదృభ్యాం అనిత వినయిచ్ఛాత్ర నికరం ముధా కుర్వత్ శ్రేష్ఠ ప్రతిభటవచో హేతురహితం నిధాయాంతర్వందే హయవదన రూపం కృతి గురో శృతి స్మృతి పురాణానాం ఆలయం కరుణాలయం నమామి భగవత్పాద శంకరం లోకశంకరం. నారాయణ సమారంభాం వ్యాస శంకర మధ్యమాం అస్మదాచార్య పర్యంతాం వందే గురు పరంపరాం. గురుర్బ్రహ్మా గురుర్విష్ణుః గురుర్దేవో మహేశ్వరః గురు సాక్షాత్ పరం బ్రహ్మ తస్మై శ్రీ గురవే నమః. సభాయ నమః. పరమ పవిత్ర వివాహ కార్యక్రమే అద్య సత్యనారాయణ స్వామి వ్రతం కర్తుం తత్పూర్వం గర్భాధాన మంత్ర హోమం కర్తుమపి వయమత్ర ఉపస్థితాః. వేద పండితానాం ఆశీర్వచనం ప్రాప్తవంతః కార్యక్రమస్య ఆరంభార్థం. అతః తస్మిన్నేవ సమయే అనంతరం శ్రోతుం మనః అంగీకరోతి. ఇదానీమేవ కించిత్ మనః అంగీకరోతి ఇతి కృత్వా కించిత్ వచనమపి శ్రావ్యతామితి భవతాం సర్వేషాం సంకల్పమనుసృత్య కించిత్ వదామి. వయం సర్వేపి భారతీయాః. భా ఇత్యుక్తే జ్ఞానం, భాయుక్తే ఇత్యుక్తే ధర్మః. ధర్మః జ్ఞానం చ యత్ర దేశే భవతి సః భారతదేశः. ఏతాదృశ పవిత్రం దేశం వయం ఆధునిక కాలే పాశ్చాత్య సంప్రదాయానుసారేణ కించిత్ పరివర్తనం కృతవంతః. సర్వేపి వివాహమేవ కర్తుం నేచ్ఛन्ति. ఇదానీం అత్ర యువకः సమానే వయసి యోగ్యే వయసి వివాహం కర్తుం ఇష్టవాన్. ధర్మ ప్రజా సంపత్త్యర్థం స్త్రియముద్వహే ఇతి అభీష్టాం కన్యాం స్వీకృతవాన్ వా? అభీష్టాం కన్యాం స్వీకృతవాన్. ఏషా కన్యా భవతः एव अभीष्टा नास्ति, मातापित्रोः अपि अभीष्टा, बन्धूनामपि अभीष्टा. अतः सर्वेषाम् इष्टा कन्या संप्रदाय विवाहे भवति. असंप्रदाय विवाहे केवलं पत्न्याः पत्युश्च प्रेम भवति, अन्ये तथैव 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 इति अङ्गीकुर्वन्ति. किन्तु वयम् अस्माकं सांप्रदायिक विवाहं कर्तुं वयम् इच्छामः इति कृत्वा
अत्र धर्मः सिद्ध्यति। भवतः विवाह संकल्पः उत्तमः संकल्पः। धर्म सिद्ध्यर्थं विवाहः। द्वितीयः अंशः प्रजा संपत्त्यर्थम्। अतएव विवाह अनुपदमेव संस्कारः वेदोक्तः संस्कारः अग्निमुखेन भवतु इति कृत्वा इदानीं होमस्यापि कर्तुं भवन्तः सर्वेपि निश्चितवन्तः। वधूः अङ्गीकृतवती, वरः अङ्गीकृतवान्। भोजनस्य विलम्बः भवति इति बान्धवाः शीघ्रतां न कुर्वन्ति। अतः शीघ्रतां न कुर्वन्ति इति कृत्वा किञ्चित् वक्तुं मम अवकाशः लब्धः। अन्यथा वक्तुमपि श्रोतुमपि दुर्लभः। उत्तमं वचनं वक्तुमपि दुर्लभं कुर्मः, श्रोतुमपि दुर्लभं कुर्मः। अतः दुर्लभं वचनं मम वचनं न, वैदिकं वचनं दुर्लभं। वेद आशीः दुर्लभा। ऋग्वेदानुसारेण वर्तते अयं वरः इति कृत्वा ऋग्वेदस्य प्राधान्यम् अनुसृत्य प्रथमं वेदस्वस्ति आरम्भं कृतवान्। अस्माकं वध्वाः श्वश्रूः प्रार्थितवती, एवं श्वशुरश्च प्रार्थितवान्। ये केचित् वेदाः अपि प्रथमम् अत्र आनेतव्याः इति। अतः अत्र आगताः चत्वारः अपि वेदपुरुषाः एव। वेदोदितः एव धर्मः अस्माभिः रक्षणीयः। यदि वेदोदितः धर्मः ब्राह्मणैः न रक्ष्यते, अन्ये रक्षकाः न सन्ति। इदानीं हिन्दुधर्मस्य वा अस्माकं ब्राह्मणधर्मस्य वा रक्षकाः बहवः अल्पाः जाताः। आनुवंशिक पौरोहित्यलक्षण, आनुवंशिक धर्मस्थापन लक्ष्यम् अस्ति इति कृत्वा अत्र वरस्य मातापितरौ एवं वध्वाः मातापितरौ च सर्वेपि वैदिकं धर्मं किञ्चित् इच्छन्ति। अतः एतादृश संकल्पः उत्तमः। धर्मः नाम किम् इति किञ्चित् आलोचनीयम्। गुणवर्धनं धर्मः। धर्मः इत्युक्ते सद्गुणवर्धनम्। एतत् सर्वेपि जनाः किञ्चित् श्रुत्वा धर्मवर्धनार्थं बाल्यतः एव वयं प्रेरयामः। धनवर्धनार्थं सर्वेपि चिन्तनं कुर्वन्ति, धर्मवर्धनार्थम् आलोचनं न कुर्वन्ति। विवाहे धनविषये बहु श्रद्धा जाता, धर्मविषये अश्रद्धा जाता। एतस्य गृहस्य अन्वेषणार्थम् अहं तत्र यशस्वी पाठशालायाः पुरतः पृष्ठतः सर्वत्र अन्विष्टवान्। तदानीम् एका बालिका लब्धा। सा आङ्ग्लपरिज्ञानं करोति, शीघ्रं शीघ्रं भवतः गृहसङ्ख्यां वदतु इति। सा सेवां कृतवती। अहम् उक्तवान्, भवती बहु सेवां कृतवती, अतः शीघ्रमेव भवत्याः विवाहो भवतु इति। किन्तु सा विवाहः मास्तु मास्तु इति कृत्वा पलायनं कृतवती। एवं रीत्या स्त्रियः अपि वा पुरुषाः अपि वा विवाहमेव न इच्छन्ति। अतः इदानीं तादृश दुरभ्यासः अस्माभिः सर्वैरपि निवारणीयः। 20 वर्षपूर्वमेव कन्यायाः विवाहः अवश्यं कर्तव्यः। वरस्यापि पुत्रस्यापि विवाहः 22-23 वर्षाभ्यन्तरे एव कर्तव्यः, अन्यथा धर्मः न तिष्ठति। वयं सर्वेपि सावधानम् आलोचयामः। धर्मस्य रक्षणार्थं पुरोहिताः मुख्याः, धर्मस्य रक्षणार्थं मातापितरौ मुख्यौ। मातापितरौ एव धनार्थं प्रेरयन्ति। वत्से भवती गच्छतु, न शृणोतु अस्माकं वचनम् इति 5 वर्षतः एव बहिः प्रेषयति। तदा अन्यत्र सामान्य जनवचनं शृण्वन्ति, सामान्य जनधर्मं पश्यन्ति, किन्तु
धर्मदर्शनं न कुर्वन्ति। अतः धर्मदर्शनं कारयितुं मातापित्रोः दर्शनमेव न भवति, बालकानां पुत्राणां पुत्रीणां च। यदा मातापित्रोः दर्शनमेव न ज्ञायते, कुटुम्बस्य दर्शनं कथं ज्ञायते? अतः कुटुम्बस्थापनमेव वत्से भवत्याः एतद् गृहे पार्नन्दी गृहे भवती आगतवती खलु? भवत्याः पार्नन्दी बालिका वा? बालकः पश्यन्तु, किञ्चित् प्रयत्नेन भवन्तः सर्वेपि संस्कृतेन वदन्ति। एतादृश प्रयत्नं सर्वेपि गृहे ब्राह्मणाः सर्वेपि कुर्युः। तदर्थमेव मम वचनम्, अन्यत् किमपि नास्ति। यदा यदा अवकाशः अस्ति तदा वयं संस्कृतेन भाषणं कुर्मः, संस्कृते प्रेरणं कुर्मः, तदा एव भारतदेशस्य भारतदेशत्वं भवति। अतः शीघ्रमेव अस्माकं परिवर्तनं कारयितव्यम्। अपि च विवाहः कृतः अभवत्, इदानीं संस्कारः, युवयोः संस्कारः न, आगामि पुत्रस्य संस्कारः गर्भाधान संस्कारः। गर्भाधान संस्कारः वरस्य वध्वाः आनन्दार्थं कार्यक्रमः न, पुत्रस्य संस्कारः भवति। किन्तु मातापितरौ एव संस्कारं पुत्रस्य नेच्छन्ति, आधुनिककालस्य प्रभावः। अतः सन्तान एव नावश्यकः इति चिन्तयन्ति, एकः सन्तानः पर्याप्तः इति चिन्तयन्ति। कृपया सर्वेपि अत्र आगताः श्रोतारः सर्वेपि केवलम् एकां कन्यां एकां बालकं न प्रसवितुं प्रयत्नं न कुर्वन्तु। कृपया वत्स, भवान् धैर्येण चतुरः पुत्रान् यदि किमर्थं धर्मस्य लोपः भवति इत्युक्ते, माता एका एव वदति धर्ममाचर धर्ममाचर, पूजां कुरु, तिलकं धारयतु इति वदति। पिता संसार व्यवस्था निर्वहणार्थं सर्वत्र गच्छति, अतः पिता वक्तुं समयं न प्राप्नोति। कः वदति? अतः विवाह समये आशीर्वचनमेव वदति। ज्येष्ठव्याः बहवः पुत्राः, एकोऽपि गयां व्रजेत्। अतः एकोऽपि वा अस्माकं धर्मसम्पत्तिः इत्युक्ते चत्वारः पुत्राः भवन्ति चेत् एतद् गृहस्य शोभा भवति। करतालध्वनिना न, भवत्याः पुत्र्याः शीघ्रं विवाहं कृत्वा चतुरः सन्तानाः किन्तु दैवात् मम एकपुत्री, गर्भदोषकारणतः एकपुत्री, किन्तु अन्येषां केषामपि गर्भदोषः न भवतु। अवश्यमेव चत्वारः पुत्राः भवन्तु वत्से, धैर्यं करोतु। आधुनिकवैद्याः अपि दुष्प्रचारं कुर्वन्ति, सन्तानेन बलहीनता भवति। सन्तानेन बलहीनता न भवति, सन्तानेन बलं भवति। धैर्यम् अङ्गीकरोतु, एषा अतीव बुद्धिमती। अतः पार्नन्दी वंशे इतोपि 5 वर्षानन्तरं यदा अहम् आगमिष्यामि तदा चतुरः पुत्रान् पुत्रीन् वा पश्यामि। अतः यदि भवतां कष्टमस्ति, पुत्रद्वयं मम कृते ददातु। यतः सन्ताने प्रेम नास्ति, जीवने प्रेम नास्ति, गृहे पाके प्रेम नास्ति। बहिर्गत्वा पाकं कुर्मः, बहिर्गत्वा भोजनं कुर्मः इति दुर्जीवनाभ्यासं कुर्मः। शुद्धम् आहारं न स्वीकुर्मः। देवता निवेदनं कृत्वा, अग्नये निवेदनं कृत्वा स्वीकरणीयमिति बुद्धिः अपि न जाता। भारतीया संस्कृतिः इदानीं कुत्र अस्ति इति आलोचनीयम्। भवान् नूतनः वरः, नूतना वधूः, प्रतिदिनं किञ्चिद्वा होमं करोतु, वैश्वदेवं कर्तुं प्रयत्नं करोतु। पिता न कृतवान्, पितामहः कृतवान्, प्रपितामहः कृतवान् इति कृत्वा
प्रपितामहस्य संप्रदायं पुनः स्थापयति। एतस्य नाम किम्? कार्तिकेय शर्मा प्रपितामहस्य पितामहस्य पितुश्च संप्रदायं रक्षति। एवं पत्युः यज्ञ संबंधेन पत्नी यज्ञ संबंधः भवत्याः निरन्तरं होमकरणेन आरोग्यं भवति, सम्पत्तिः भवति। श्रियमिच्छेत् हुताशनात्, हुताशनात् अग्नेः द्वारा उत्तम सम्पत्तिः भविष्यति। अन्या सम्पत्तिः दुस्सम्पत्तिः, दुर्व्यय सम्पत्तिः। वयं दुर्व्यय सम्पत्तिं नेच्छामः, सुव्यय सम्पत्तिम् इच्छामः। माता पिता च स्वसम्पादितं धनं वेदपण्डिताय भवतु, शास्त्रपण्डिताय भवतु, धर्म जनानां कृते दानार्थं भवतु इति दानार्थं धनं सम्पादितवन्तः। यदि दानार्थं धनं न सम्पाद्यते तर्हि तद्धनं दुर्धनं भवति। अतः भवान् सम्पादयतु, एकहस्तेन सम्पादयतु, द्वितीयहस्तेन सम्पादयतु, उपरि हस्तेन सम्पादयतु, अधो हस्तेनापि सम्पादयतु, किन्तु धर्ममेव चिन्तयतु। अतः धर्मचिन्तनेन भवतः धनं सर्वमपि पवित्रं भवति। दानेन धनं पवित्रं भवति, सन्तानेन कुलं पवित्रं भवति। एवं धर्म आचरणेन जनानां सर्वेषाम् आदर्श कुटुम्बं भवति। माता पित्रोः अनुसरणं करोतु। माता यथा सर्वत्र अनुसरोति, श्वश्रूः यथा अस्ति। इदानीं माता कुत्र अस्ति? भवत्याः माता कुत्र अस्ति? कल्याणी मातुः नमस्कारः। आगच्छतु माता, आगच्छतु आगच्छतु। अत्र पितापि अस्ति वा? आगच्छतु महोदय। अत्र माता च पिता च द्वौ अपि आगतौ। अत्यन्तं श्रद्धया वर्धिता भवती माता, श्रद्धया वर्धितवती। भवती यथा उत्तमगृहिणी पुत्रीमपि उत्तमगृहिणीं कृतवती। एवं पिता अपि पोषितवान्, ज्येष्ठानां वचनं शृणु शृणु इति बोधितवान्। अतः एषा वधूः दर्शनेनैव मुखे पश्यतु, हासः आनन्दः कथं वर्तते पश्यतु महोदय। अतः एतादृश आनन्दवती कुलस्य दीपं भवति, भवतां वंशस्यापि दीपिका भवति, एतस्य पार्नन्दिवंशस्यापि दीपिका भविष्यति। अतः अवश्यमेव एतादृश धर्मप्रबोधनार्थम् एका पुत्री आवश्यकी, द्वे पुत्र्यौ इति न वदतु, चत्वारः अवश्यं। रहस्य भाषणमपि सभायां शृण्वन्ति, कलबाधने कुर्वन्ति, किन्तु आचरणे कष्टं प्राप्नुवन्ति। अतः मास्तु, वर्षे चतुरः पुत्रान् अधिकान् भवत्तर्हि महोदयस्य शिरसि स्थापयतु इति वदतु। अतः यदि भवत्याः अधिकः भारः अस्ति मम कृते ददातु, अहम् एकं वेदपण्डितं करोमि, एकं शास्त्रपण्डितं करोमि, एकं ऋग्वेदपण्डितं करोमि, एकं यजुर्वेदपण्डितं करोमि, एकं धर्मशास्त्रपण्डितं करोमि, ततः अर्पयतु। अतः चतुरः पुत्रान् प्राप्नोतु। वरङ्गल् मध्ये भद्रकाली माता वर्तते। भद्रकाली भद्रं करोति, एवं भयंकर रूपमपि धारयति। वयं भद्रकालीम् अनुसरामः। भवतोः पादपीडा भवति, उपविशतु। अतः भद्रकाली अनुग्रहेण, वरङ्गल् इत्युक्ते भद्रकाली, भद्रकाली अनुग्रहेण भद्रकाल्याः 100-सहस्रं बालकाः बालिकाः सन्ति। वरङ्गल् जनाः सर्वेपि भद्रकाली पुत्राः पुत्र्यः। किमर्थं भयं वत्से? भयं मास्तु। अतः चतुरः धर्मार्थम्, अर्थार्थं, कामार्थं, मोक्षार्थं चतुरः पुत्रान् अनुभवति। मया अङ्गीकृतम्। धर्मः बलात् करणेनैव धर्मः भवति। भवत्याः इच्छावस्थे, भवतः इच्छा वत्सा इत्युक्ते धर्मः न सिद्ध्यति। पाठं पुत्रं पाठशालां प्रेषयामः, पाठशालां नेच्छति पुत्रः, किन्तु पाठशालां बलात् प्रेषयामः, धर्मो भवति। वेदमन्त्रं भवान् पठितवान् वा बाल्ये? बाल्यतः एव इच्छा वा? बलात्कारेण एकः वेदाध्ययनं कृतवान्, इदानीं
वेद अध्ययनेन जगत् कल्याणम् आचरति। एवमेव स्मार्ताध्ययनमपि वयं बलात् आचरामः, इदानीं सुखजीवनं प्राप्नुमः, अन्येषां सुखजीवनं स्थापयामः। अतः ब्राह्मणधर्मः हिन्दुधर्मः अन्यः नास्ति। जनगणना भवति, जनगणना समये सर्वेपि ब्राह्मणाः, सर्वेपि क्षत्रियाः, वैश्याः, ब्राह्मणानुसारिणः सर्वेपि एकं प्रतिज्ञां कुर्वन्तु, अहं संस्कृतं जानामि। अहं संस्कृतं न पृच्छति, भवतः मातृभाषा तेलुगु इति लिखित्वा अहं गच्छामि, तथा न, मातृभाषां लिखतु। संस्कृतं मम मातृभाषा, तेलुगु मम मातृभाषा, हिंदी मम मातृभाषा, भवतोः पुत्रस्यापि भाषा संस्कृतभाषा इत्यपि वदतु। अतः एकमेव अन्ते समापयामि। बहु कष्टं कल्पितवान्, नास्ति नास्ति इत्युक्ते अधिकभाषणं भवति। अतः एकमेव वचनं वदामि। पृथ्वी सौरभ सूक्ष्मे जलमथो स्नेहं मिथो माधुरीं वह्नि रूपरुचि मरुत् मृदुबलं वैशाल्यवाण्यौ प्रियत् बुद्धिं च अरुजमर्यमा हिमकरः संतोष संलादने संतः संततिमाशिषो ददतु वां शम्भोर्हरेर्मूर्तयः। एतद् नूतनगृहं, नूतनगृहनिर्माणं कृत्वा गृहिणीं स्वीकृतवान्। गृहिणी गृहमुच्यते। गृहे किं भवेत्? भूमिः भवेत्। भूमिः सर्वत्र भवति, किन्तु अतिथीनाम् आगमनार्थं भूमिर्भवेत्। एतद् गृहस्य भूमिः किमर्थः इत्युक्ते अतिथीनां सत्कारार्थं, गृहस्थस्य गृहं रक्षणार्थमेव। भवतयोः गृहं न, अतिथीनाम् अस्मादृशाम् आगतानां जनानां निवासार्थं गृहं। मम गृहम् इति न वदतु वत्से, भवतः गृहं न, भवत्याः गृहं न, एतद् अतिथीनां गृहं। तत्र रक्षणार्थं वयं स्मः। अतः भूमिरावश्यकी। भूमिः सहनं ददातु वत्से, संस्कारं ददातु वत्स। पृथ्वी सौरभ सूक्ष्मे संस्कारं, संस्काररूप सुगन्धं ददातु। सहनरूप शक्तिं स्त्रियः दद्यात्। आधुनिककाले स्त्रीणां सहनशक्तिर्नास्ति, पुरुषाणां सहनशक्तिरेव नास्ति, किन्तु युवयोः दम्पत्योः भूमिः सहनशक्तिं ददाति, भूमिः संस्कारगन्धं ददाति। जलमथो स्नेहं मिथो माधुरीं। जलस्य लक्षणं, जलस्य लक्षणं, गृहे जलम् अस्ति वा? अस्ति वा? अस्ति। अतः गृहे जलम् आवश्यकं। जलं किं करोति? केवलं पिपासां पूरयति न, जलं स्नेहधर्मं रक्षति। जलस्य स्पर्शेन अत्र स्पर्शः भवति जलस्य। एवं स्नेहं माधुरीं, जलस्य धर्मः मधुरत्वम्। आकाशात् स्वच्छं जलं मधुरं भवति। अतः जलं स्वच्छता स्वीकरोतु, जलद्वारा स्वच्छतां स्वीकरोतु, जलद्वारा स्नेहं वर्धयतु। गृहस्थः कैरपि सह विरोधं न कुर्यात्, सर्वैः सह स्नेहं कुर्यात्। अतः गृहस्थधर्मः। मम विवाहः अभवत्, अहं मम पत्न्या च गच्छामि इत्येवं चिन्तनं न करोतु। अहं पत्न्या सह अस्मि, पूर्वम् आतिथ्यं दातुं न शक्नोमि, इदानीम् अहम् आतिथ्यमपि ददामि, आगच्छतु। वत्से पाकं करोति वा? करोति। अतः पाकं करोति इति कृत्वा उत्तमपाचिकां कृतवती भवत्पुत्रीम्, अतः धन्यवादः। केचन आधुनिकाः मम पाकं न जानामि, पाकमपि करोति, आतिथ्यमपि निर्वहति, धर्ममपि निर्वर्तयति भवान्। अतः स्नेहं मिथो माधुरीं वह्नि रूपरुचि। इदानीम् अग्नेः पूजा भवति, अग्नेः प्रतिष्ठा भवति, तेन किं भवति इत्युक्ते अग्निद्वारा सुन्दरं रूपम् इतोपि सुन्दरं भवति। रूपम् उत्तमं सुन्दरं रूपम् अग्नि उपासनेन भवति। एवमेव रुचिम् आसक्तिं यदि अग्नि उपासनं कुर्मः भार्याभर्तरोः प्रेम वर्धते। अतः अन्योन्य प्रेम शक्ति वर्धनार्थम् अग्निः आवश्यकः। एवं वायुः, गृहे वायुरस्ति वा?
गृहे वायुसञ्चारः अस्ति वा? अस्ति अस्ति उत्तमम्। अतः वायुः किं भवति? वायुः मृदुः भवति, बलवत् भवति। बलवान् वायुः मृदुः अपि भवति। एवमेव मृदुः धर्मवचन प्रारम्भः भवति। कठिनवचनं कदापि न वदतु महोदय। सा कुतश्चित् आगतवती, कुत्रचित् वृद्धवती, भवद्गृहस्य दीपिका जाता, अतः प्रेम्णा पश्यतु। वत्से मम पतिः प्रेम्णा पश्यति इति कृत्वा यथेष्टं मम आज्ञां करोतु इति न वदतु। स्वेच्छया परस्परं चिन्तयित्वा कार्यं कुरुतम्। अतः वायुरिव मृदुत्वं, वायोरिव बलमपि आवश्यकम्। वायोरिव बलं, वायोरिव मृदुत्वं भवति। वैशाल्यवाण्यौ वियत्। आकाशः अपि अस्ति। आकाशः नाम खाली, एवमेव उपरि एव न, अत्रापि खाली अस्ति। खाली अस्ति इति कृत्वा वयं सर्वेपि आगताः उपविष्टाः। यदि खाली नास्ति तत्र बहिर्भवामः। अतः गृहं विशालं। गृहमेव न, अनयोः दम्पत्योः हृदयमपि विशालम्। हृदयमपि विशालम्। अतः वाणी, मधुरवाणी, संस्कृतवाणी अपि भवति। भवान् गोकुलं जानाति वा? गूगुल् पंडितः सर्वान् शब्दान् गूगुले स्थापयति, गोकुले स्थापयति। गूगुलं नाम गूगुलं न, गोकुलं। गौः नाम शब्दः। शब्दानां समूहः यत्र भवति, ग्रहाणां नक्षत्राणां सञ्चारः यत्र भवति, तद् गोकुलम्। अतः भवत् सङ्गणकयन्त्रद्वारा ये शब्दाः भवान् टै करोति, ते सर्वेपि कुत्र सन्ति? आकाशे सन्ति। अतः सः आकाशः प्रथम शब्दं वदति, ओंकारश्च अथ शब्दश्च द्वावेतौ ब्रह्मणः पुरा कण्ठं भित्त्वा विनिर्यातौ तेन माङ्गलिकौ उभौ। अतः ओम् इति प्रारम्भं कुर्वन्ति वेदस्य। ओम् इति, अथ इति, अथ शब्दानुशासनम्, अथातो धर्म जिज्ञासा, अथातो ब्रह्म जिज्ञासा इति अथ इति शब्दम्, ओम् इति शब्दं वयम् अत्र वदामः। तत् मङ्गलम् इति कृत्वा। अतः सर्वोऽपि शब्दः मङ्गलकरः। संस्कृतशब्दः अतीव मङ्गलकरः। अत्यन्तमङ्गलकरशब्दं वदतु, अतीव मङ्गलकरशब्दं भवती अपि श्रावयतु। मधुरसंस्कृतसङ्कल्पं करोतु। भवान् अपि मधुरसङ्कल्पं करोतु। एवं बुद्धिं च अरुजम् अर्यमा। अर्यमा सूर्यः। सूर्यस्य किरणाः गृहे आगच्छन्ति वा? प्रसरन्ति वा सूर्यकिरणाः? चन्द्रकिरणाः अपि? सूर्यः अपि बुद्धेः अधिष्ठाता। अतः सूर्यः प्रतिदिनम् आगच्छति, बुद्धिं ददाति, आरोग्यं भास्करादिच्छति। बुद्धिः सम्यक् अस्ति तर्हि आरोग्यं सम्यक् भवति। बुद्धिः सम्यक् नास्ति, आरोग्यं सम्यक् न भवति। अतः बुद्धिद्वारा आरोग्यमपि सिद्ध्यति। एवं चन्द्रः मनसः कारणं, मनसः गुणदोषाणां चन्द्रः कारणम्। अतः चन्द्रः अपि अत्र गृहे तिष्ठति। चन्द्रः एककलयापि सन्तोषं प्राप्नोति, 15 कलाभिरपि 16 कलाभिरपि सन्तोषं प्राप्नोति, सन्तोषं जनयति। अतः भवान् अपि अधिक ऐश्वर्यसत्त्वेपि सन्तुष्यतु, सन्तोषयतु। एक अल्प ऐश्वर्यम् अस्ति चेदपि सन्तोषं प्राप्नोतु, अल्पसन्तुष्टिः भवतु, सर्वसन्तुष्टिरपि भवतु। एवं यजमानाः अत्र आगताः सत्कर्मनिरताः, यजन याजन अध्ययन अध्यापन दान प्रतिग्रह कर्माणः अत्र उपस्थिताः पुरोहिताः धार्मिकाः जनाः, ते सर्वेपि भवतः सन्ततिं ददति। एते सर्वेपि सन्ततिं किं कुर्वन्ति? अहं खलु सन्ततिं कारयामि किल? सन्ततिः नाम उत्तमसन्ततिः। सज्जनसहवासं कुर्मः तर्हि उत्तमसन्ततिः भवति। सज्जनसहवासं न कुर्मः तर्हि उत्तमसन्ततिः न भवति। अतः धार्मिकजनैः सह निरन्तरं परिचयः भवतु, तदा सुसन्तानः भवतु। अपि च आशिषः। एते सर्वेपि वयं किमर्थमागताः? विवाहः भवतः, आनन्दः भवतः, गृहप्रवेशः भवतः, भोजनं भवतः। वयं सर्वेपि किमर्थं भोजनं कुर्मः?
భోజనం కేవలం న కుర్మః వయం సర్వేపి తత్ర గృహే సేవాం కుర్మః భోజనం ఆధునికకాలే సర్వేపి ఆగచ్చन्ति टिप टाप कृत्वा गच्छन्ति तत्र यजमानस्य सहकारं न करोति शीघ्रं भोजनं कर्तव्यम् इति एवं पलायनं कर्तुम् इच्छन्ति अतः एतादृश सम्प्रदायः न पूर्वकाले परस्पर सहकारार्थमेव वयम् आगताः अत्र आगताः वयं सर्वेपि युवयोः आजीवनं वयं सर्वेपि सहकारिणः भवामः भवती अपि अहम् एकाकिनी न चिन्तयतु माता पिता यथा भवति वयं सर्वेपि भवत्याः अधीने स्मः नूतनगृहमिति न चिन्तयतु सा उत्तमा गुणवती श्वशुरः अपि उत्तमः अतः उत्तम सम्पत्तिं प्राप्तवती भयं न करोतु स्वगृहे इव सुखं तिष्ठतु माता एतावत्पर्यन्तं माता एषा इतः परं सा माता एतावत्पर्यन्तं सः पिता इतः परं सः अतः एतादृश भवानपि ओ मम मातरं स्वीकरणं पश्यामि इति न चिन्तयतु एषापि भवतः माता सा यथा पिता सोऽपि सः गायत्री रोड नंबर 2 एवम् अधिकभाषणं कृतवान् भवतां मुखे कष्टं समयं खादितवान् अतः भवतां विलम्बो भवति अत्र समापयामि మళ్ళీ వెనకకి రావాలి అన్న గాయత్రి అయిపోయాక వాసన పురుషశ్చేంద్రియ ఆయుష్యేంద్రియే ప్రతిష్టతి శోభాన కళ్యాణః మహాదేవ మనమందరం కూడా చాలా ధన్యజీవులం ఎందుకంటే నడిచే నారాయణుడుగా ఆధునిక వాల్మీకిగా సరస్వతి పుత్రుడు వారు అక్కడ బాలపల్లిలో ఉన్నప్పుడు మేము వెళ్ళాము వాళ్ళ ఇంట్లో పని చేసేవాళ్ళు వారిని ప్రాచ్య కళాశాలకు తీసుకువెళ్ళేటువంటి రిక్షా పుల్లలు కూడా సంస్కృతమే మాట్లాడాలి గేటు ఓపెన్ చేసినామంటే సంస్కృతం మాట్లాడాలి లేకపోతే మౌనంగా ఉండాలి అదొక నియమంగా పెట్టుకొని అప్పటి కాలంలో తెలంగాణ అంటే చాలా దిగదురుపుగా ఉండేది ఆంధ్ర వాళ్ళు కానీ వారి కృషితో మన మెదక్ జిల్లా రామాయంపేట నుంచి అక్కడికి వెళ్ళి ఆంధ్రాలో చక్కగా గండపెండేరము పొందినటువంటి సత్కారం పొందినటువంటి గొప్ప మహామనిషి సోదర ప్రభాకర శాస్త్రి గారు కోవూరు బాలపల్లి కోవూరులో చాలా ప్రాచ్య కళాశాలలో పనిచేశారు అలాగే విశ్వవిద్యాలయాలు పెట్టినటువంటి పాఠశాలలో చెప్పారు ఎంత ఆనందం ఏంటంటే వారి యొక్క అన్నగారైనటువంటి దోర్పల విశ్వనాథ శాస్త్రి గారు సప్తతి పూర్తిలా మేము వారిని చూస్తే ఆశ్చర్యపడ్డాం జ్యేష్ఠ భ్రాత పితృ సమా అనేటువంటి వాక్యానికి వారు మాకు అక్కడ సాదృశ్యంగా చూచారు ఆయన సప్తతి పూర్తిలో తాతగారిని తన భుజాల మీద ఎక్కించుకొని స్టేజ్ ఎంత తిరిగారు ఆ వయస్సులో కూడా ఎంత ఆనందం కలిగి అన్నదమ్ముల యొక్క అన్యోన్యత ఎంత అంటే విషయం చాలా చక్కగా చెప్పారు అందుకే ఇప్పుడు వచ్చే జనగణన గురించి చెప్పారు ఇవాళ అందరికి మెసేజ్లు వచ్చి ఉంటాయి బహుశా ఎందుకంటే నిన్ననే రిపోర్ట్ అయింది కాబట్టి అందరూ కూడా తప్పనిసరిగా మాతృభాష మొదలు సంస్కృతం తర్వాత మిగతా భాష సెకండ్ లాంగ్వేజ్ గా చెప్పుకోవాల్సిందిగా వారి యొక్క సూచన అందరం అంగీకరించాలి ఇటువంటి వారు మనకు ఇటువంటి సంప్రదాయాన్ని కార్తీకేయ శర్మ సింధూర చాలా అదృష్టవంతులు ఇంత గొప్పైనటువంటి వాక్యాలు చెప్పారు నలుగురు పుత్రుని కావాలి ఇటు వేదాభ్యాసం దేశ రక్షణకు కుటుంబ రక్షణకు అన్నింటికీ సంతానమే ముఖ్యం సంతానం మొదలమే ప్రథమ కర్తవ్యం అట్లా అందరం కూడా బహు సంతానవతులు కావాలి పూర్వకాలంలో వారు చెప్పారు ఒకసారి ఒక కార్యక్రమాన్ని వెళుతూ ఉంటే ఇంటి మనిషి కొంతమంది పిల్లల్ని వేసుకొని బస్సు ఎక్కుతున్నారు కండక్టర్ తీసుకొచ్చింది ఏమన్నా ఇంతమందిని వేసుకొచ్చావు ఎక్కడికి ఇంతమంది పిల్లల్ని వేసుకొని వచ్చావు ఎక్కడ పోతున్నావు అమ్మా అన్నారంట అంటే లేదంటే మా దగ్గర చుట్టాల పెళ్లి ఉంటే అందుకే వెళుతున్నాను అని చెప్పారు అది పూర్వ దిక్కు ఎందుకు అంతమందిని తీసుకెళ్తున్నారు అంటే దగ్గర పెళ్లిల చుట్టాల పెళ్లి అని చెప్పారు చుట్టాలు ఇంతమంది ఎందుకమ్మా అంటే ఇప్పుడు తీసుకొచ్చింది పావుమందినే పావుమంది ఇంకో ఉన్నారు అంత గొప్ప సంతానవతికే మనం మొట్టమొదటి తాంబూలం ఇస్తాం అటువంటి సంతానానికి హిందూ జాతి శ్రేణి వారు అందరికీ సభాముఖంగా చెప్పినారు వారికి మా పార్వతి వంశస్థుల ఎందు మా కుటుంబం పక్షాన హృదయపూర్వకంగా అంజలి ఘటిస్తూ ధన్యవాదాలు సమర్పణ చేస్తూ